येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। अस्मिन् व्याख्याने अहं कारकाणां विषये विवक्ष्यामि। प्रथमतया कारकं नाम किम् इति वयं जानीमः। क्रियान्वयी कारकम् इत्युच्यते। नाम कारकं क्रियापदं साक्षात् परम्परया वा अन्वेति। उदाहरणार्थं पश्यामः। पाचकः पचति। अत्र कर्तृकारकम् अस्ति। कर्तृकारकेण अन्विता पाकक्रिया इति अन्वयः। बालः कटे उपविशति। कर्तृकारकेण अधिकरणकारकेण च अन्विता उपवेशनक्रिया इति अन्वयः। इदानीं वयं षट्कारकाणि पश्यामः। प्रथमकारकं भवति कर्तृकारकं। स्वतन्त्रः कर्ता इति सूत्रमस्ति। क्रियायां स्वातन्त्र्येण विवक्षितः अर्थः कर्ता स्यात्। स्वातन्त्र्यं नाम अत्र क्रियाश्रयत्वं। क्रियाश्रयः कर्ता इत्युच्यते। उदाहरणार्थं पश्यामः। पाचकः पचति। अत्र पच् धातुः अस्ति। अत्र पाकक्रिया वर्तते। पाकक्रिया कुत्र अस्ति? पाचके अस्ति। पाकक्रियायाः आश्रयः पाचकः, अतः पाचकः कर्ता भवति। अग्रिमं कारकम् अस्ति कर्मकारकं। कर्तृरीप्सिततमं कर्म इति सूत्रमस्ति। कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात्। कर्ता काञ्चित् क्रियां निर्वर्तयति। तया क्रियया किञ्चित् फलं जायते। तच्च फलं यत्र सम्बद्धं भवतु इति इच्छति तत् कर्मसंज्ञां प्राप्नोति। उदाहरणार्थं पश्यामः। रामः ग्रामं गच्छति। अत्र गम् धातुः अस्ति। गम् धातोः अर्थः संयोगरूपं फलं तदनुकूलव्यापारश्च। व्यापाराश्रयत्वात् रामः अत्र कर्ता। संयोगरूपं फलं कुत्र अस्ति? फलं ग्रामे अस्ति। फलस्य आश्रयः भवति ग्रामः, अतः ग्रामस्य कर्मत्वं भवति। अग्रिमं कारकम् अस्ति करणकारकं। साधकतमं करणम् इति सूत्रमस्ति। क्रियासिद्धौ प्रकृष्टोपकारकं कारकं करणसंज्ञं स्यात्। उदाहरणार्थं पश्यामः। रामः यानेन ग्रामं गच्छति। अत्र गम् धातुः अस्ति। क्रियाश्रयत्वात् रामः कर्ता, फलाश्रयत्वात् ग्रामः कर्म। अत्र गमनक्रिया वर्तते। गमनक्रियायाः साधनं यानम्, अतः यानस्य करणसंज्ञं भवति, नाम करणत्वं भवति। अग्रिमं कारकम् अस्ति सम्प्रदानकारकं। कर्मणा यमभिप्रेति स सम्प्रदानम् इति सूत्रमस्ति। उदाहरणार्थं पश्यामः। कृष्णः मित्राय पुस्तकं ददाति। अत्र दानक्रिया वर्तते। क्रियाश्रयत्वात् कृष्णः कर्ता, फलाश्रयत्वात् पुस्तकं कर्म। कर्मभूतेन पुस्तकेन कर्ता कृष्णः मित्रम् अभिप्रेति, अतः मित्रस्य सम्प्रदानत्वं भवति। अग्रिमं कारकम् अस्ति अपादानकारकं। ध्रुवमपाये अपादानम् इति सूत्रमस्ति। अत्र अपायः नाम विश्लेषः, ध्रुवं नाम अवधिभूतं। विश्लेषे साध्ये अवधिभूतं कारकम् अपादानं स्यात्। विभागाश्रयः अपादानम्। उदाहरणार्थं पश्यामः। वृक्षात् पर्णं पतति। अत्र पतनक्रिया वर्तते। पतनक्रियायाः आश्रयः पर्णं भवति, अतः पर्णम् अत्र कर्ता। अत्र विभागाश्रयः वृक्षः, अतः वृक्षस्य अपादानत्वं भवति। अग्रिमं कारकम् अस्ति अधिकरणकारकम्। आधारः अधिकरणम् इति सूत्रमस्ति। कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः कारकम् अधिकरणसंज्ञः स्यात्। कर्तरि विद्यमानक्रियायाः कर्मणि विद्यमानफलस्य वा आधारः अधिकरणसंज्ञको भवति। उदाहरणार्थं पश्यामः। बालः कटे उपविशति। अत्र उपवेशनक्रिया वर्तते। क्रियाश्रयत्वात् बालः कर्ता। तस्याः क्रियायाः आधारः कटः, अतः कटस्य अधिकरणत्वं भवति।
षष्ठीविभक्तेः कारकं न भवति, क्रियान्वयी कारकम् इत्युच्यते। किन्तु षष्ठीविभक्तिः क्रियापदं न अन्वेति। उदाहरणार्थम् अयोध्यायाः राजा धेनुं हस्तेन निर्धनाय गोष्ठात् गङ्गातीरे ददाति इति वाक्यम् अस्ति। अत्र ददाति इति चेत् कः ददाति, किं ददाति, कस्मै ददाति, कुत्र ददाति, केन ददाति इति प्रश्नाः आगच्छन्ति। किन्तु कस्य ददाति इति न आगच्छति। अतः षष्ठीविभक्तिः स्वस्वामिभावादिसम्बन्धः इति कथ्यते। सा विभक्तिः नामपदाय क्रियापदाय च सम्बन्धं दत्त्वा अन्वेति। एष एव अस्य व्याख्यानस्य विषयः आसीत्। अग्रिमे व्याख्याने मिलिष्यामः। धन्यवादाः।